अथ गणेशस्तवः। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णं परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेम। परब्रह्मरूपं गणेशं भजेम। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णं परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेम। परब्रह्मरूपं गणेशं भजेम। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेम। परब्रह्मरूपं गणेशं भजेम। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेम। परब्रह्मरूपं गणेशं भजेम। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशं परब्रह्मरूपं गणेशं भजेम। परब्रह्मरूपं गणेशं भजेम। परब्रह्मरूपं गणेशं भजेम। परब्रह्मरूपं गणेशं भजेम। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशं परब्रह्मरूपं गणेशं भजेम। परब्रह्मरूपं गणेशं भजेम। परब्रह्मरूपं गणेशं भजेम। परब्रह्मरूपं गणेशं भजेम। अथ श्री गणपति अथर्वशीर्ष स्तोत्रम्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येयमाक्षजत्राः स्थिरैरङ्गैर्तुष्टुवागुंसस्तनोभिः व्यशेम देवहितं यदायुः। ॐ स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि
त्वमेव सर्वं खल्विदं ब्रह्मासि तं साक्षात् आत्मासि नित्यं मृतं वक्ष्मि सत्यं वक्ष्मि अवत्तं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानूचानवशिष्यम् अवपश्चात्त अवपुरस्तात्त अवोत्तरात्त अवोच्चोर्ध्वात्त अवाधरात्त सर्वतो मां पाहि पाहि समन्तास्तं वाङ्मयस्तं चिन्मयः त्वमानन्दमयस्तं ब्रह्ममयः तं सच्चिदानन्दाद्वितीयोऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तत्तिष्ठति सर्वं जगदिदं तैलेमेष्यति सर्वं जगदिदं तै प्रत्येति तं भूमिरापो नलो निलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तमवस्थात्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यम् तं शक्तित्रयात्मकः तं योगिनो ध्यायन्ति नित्यम् तं ब्रह्मा तं विष्णोस्तं रुद्रास्तं इन्द्रास्तं अग्नेस्तं वायोस्तं सूर्यास्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरो गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तमनुष्यरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः शैषा गणेशविद्या गणकर्षिः निचरद गायत्री छन्दः गणपतिदेवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हदञ्चावरदं हृदञ्चावरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाशसं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगे योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः एदथर्षियोद्धीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नवाद्यते स सर्वतः सुखमेद्यते सायं धियानो दिवस्कृतं पापं नाशयति प्रातर्धियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधियानो पविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमधर्मशीर्षस्यान्यदेयं यो यदि मोहाद्दास्यति स पापीयान् भवति सर्वशास्त्रार्थवर्त्नां यं यं कामं धीयते तं तमेनेन साधयते अनेन गणपतिर्विषिञ्चते स वाग्मी भवति चतुर्थ्यां मनस्रन्नज्जयति स विद्यावान् भवति इत्यर्वर्णं वाक्यं ब्रह्माद्यावर्णं विदात् न बिभेति कदाचनेति यो दुर्वाङ्कुरैर्यजति
स वै श्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति शमेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमाप्नोति यः साज्यं साभिवर्जयति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणानां समग्रयित्वा सूरवर्चयस्वी भवति सूरगृहे महानद्यां प्रतिभासन्निधौ वा जप्त्वा सिद्धिरेत् मन्त्रोन् भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वं विद्भवति स सर्वं विद्भवति य एवं वेद इत्युपनिषता हरिः ओम् गणपत्यथर्वशीर्ष सम्पूर्णम्। अथ श्रीगणेशपञ्चरत्नम् मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। ॐ गणेशाय नमः। ॐ गणेशाय नमः। न ते तरातिभीकरं नवोदितार्कभास्वरं नमत्सुरारिनिर्जरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। ॐ गणेशाय नमः। ॐ गणेशाय नमः। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम्। ॐ गणेशाय नमः। ॐ गणेशाय नमः। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। ॐ गणेशाय नमः। ॐ गणेशाय नमः। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। ॐ गणेशाय नमः। ॐ गणेशाय नमः। महागणेशपञ्चरत्नमादरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात् समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। ॐ गणेशाय